ओम श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र भुवादिप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्माकं क्रमे तत्र 52तमः पाठः गतपाठः प्रवृत्तः। अस्मिन् 52 पाठे तत्र सर्वादौ अत एकहलमध्यनादेशादेर्लिटि इति सूत्रगतानि प्रत्युदाहरणानि अस्माभिः दृष्टानि। नाम दलप्रयोजनं किं भवति अत्र सर्वादौ तावत् तत्र नाम तपरकरणं कुतः नाम अतः अत एकहलमध्यनादेशादिर्लिटि इत्यत्र अतः इति पदे तपरकरणं कुतः कृतं वर्तते इति चेत् ररासे इत्यत्र दीर्घस्य आकारस्यापि तत्र एत्वं वा अथवा अभ्यासलोपः तत्र न स्यात् दीर्घाकारयुक्तस्य धातोः अपि इति तत्र उक्तं। तदनन्तरम् एकहलमध्ये इति कुतः उक्तम् इति चेत् तत्सरतुः इत्यादिषु एत्वाभ्यासलोपो न भवतः, यतोहि असंयुक्तहल्मध्यस्थत्वं तत्र न वर्तते अकारस्य अतः। तदनन्तरम् अनादेशादेः इति कुतः इति चेत् चकणतुः इत्यादिषु एत्वाभ्यासलोपौ यथा न स्यात्, यतोहि तत्र चकणतुः इत्यत्र अभ्यासः नाम तत्र आदिः आदेशः नाम ल्यण्निमित्तादेशादिकम् अङ्गम् अस्ति। तत्र ककारस्य कोहोश्चु इत्यनेन चुत्वं जातं वर्तते अभ्यासस्य। तच्च लिटं निमित्तीकृत्य एव सम्भवति, यतोहि लिटं निमित्तीकृत्य एव अभ्यासः लभ्यते। यतोहि लिटं निमित्तीकृत्य द्वित्वं भवति, द्वित्वं निमित्तीकृत्य एव च अभ्यासः लभ्यते इति कारणात्। ततः लिटा आदेशविशेषणात् इह स्यादेव नेमिथ इति सेः इति च नाम प्रकृते आद्यस्य नाम धातौ विद्यमानस्य आदेः आदेशः जातः भवति, परन्तु सः आदेशः लिटन् निमित्तीकृत्य न जातः भवति। तत्र नेमिथ इत्यत्र णमधातोः णोनः इत्यनेन णत्वं भवति। सेः इत्यत्र तु शः मर्षणे इति धातोः षकारस्य धात्वादेशः सः इत्यनेन सत्वं भवति। तयोः द्वयोः सूत्रयोः कृते तत्र लिटः अपेक्षा नास्ति। अस्तु, तदनन्तरं तत्र स्कुदि आप्रवणे इति धातोः सन्दर्भे सूत्रं पठितम्। इदितोऽनुं धातोः नाम इदितः ये भवन्ति धातवः तद्विषये तत्र नुमागमः वक्तव्यः इति कृत्वा तदिदम् उक्तं। ततः स्कुन्दते चुस्कुन्दे इति रूपद्वयं साधितं। ततः श्विदि श्वैत्ये नाम रूपद्वयमिति नाम मूले रूपद्वयं प्रदत्तं, परन्तु स्कुदि धातोः अन्यानि सर्वाणि रूपाणि अस्माभिः उच्चारितानि उक्तानि। ततः श्विदि श्वैत्ये इति धातुः पठितः। अयम् अकर्मकः भवति। श्विन्दते शिश्विन्दे इत्यादीनि रूपाणि दृष्टानि। वदि अभिवादनस्तुत्योः इति धातुः भवति। वन्दे ववन्दे इत्यादीनि रूपाणि अस्य च धातोः दृष्टानि। भदि कल्याणे सुखे च इति अर्थद्वये भवति, अतः बन्धते बबन्धे इत्यादीनि रूपाणि अस्य धातोः अपि दृष्टानि। तदनन्तरं मदि स्तुतिमोद मदस्वप्नकान्तिषु इति त्रयोदशः धातुः पठितः। तस्य च मन्दते ममन्दे इत्यादीनि रूपाणि दृष्टानि। ततः स्पदि किञ्चित् चलने इति अस्मिन् अर्थे विद्यमानस्य स्पदि इति धातोः स्पन्दे षट्पूर्वाः खयः इत्यनेन पस्पन्दे अर्थात् लिटि, अन्यानि च तत्र स्पन्दिता स्पन्दिष्यते इत्यादीनि रूपाणि तत्र दृष्टानि।
ततः क्लिदि परिदेवने, परिदेवनं नाम शोकः इति अर्थः तत्र उक्तः। सकर्मकः अयं धातुः वर्तते। उदाहरणमपि तत्र उदाहरणमुखेनैव तत्र क्रियापदं प्रस्तुतं। क्लिन्दते चैत्रम् इति। नाम चैत्रस्य अभावे चैत्रस्य कृते क्लिन्दते नाम क्लेशं प्राप्नोति इति तत्र उक्तम्। अतीतं चैत्रं स्मृत्वा क्लिश्नाति इत्यर्थः इति उक्तम्। सम्यक्। ततः अस्य अन्यानि यानि रूपाणि सन्ति तानि अद्य वक्तव्यानि सन्ति, नाम अग्रिमपाठे। एतावान् विषयः अस्माभिः तत्र गते पाठे पठितः। क्लिदधातोः लट्लकारान्तानि रूपाणि तत्र साधितानि। ततः अग्रे रूपाणि अधुना अस्माभिः साधनीयानि वर्तन्ते। सम्यक्। तत्र एतावान् विषयः गते पाठे पठितः। अयं च कः पाठः? 52तमः पाठः अस्माकं क्रमे सम्पन्नः। अधुना तावत् भुहादिप्रकरणस्य अस्य अस्माकं क्रमे 53तमः पाठः आरब्धो भवति। समीचीनम्। तत्र 53 अस्मिन् पाठे तदेव क्लिदधातोः लिटि यद्रूपमेकं दत्तं मूले किं चिक्लिन्दे एवं खलु। व्याख्याता अपि तत्र कथयन्नस्ति चिक्लिन्दे इति कथयति। अभ्यासे ककारस्य च्युत्वेन केन च्युत्वं भवति? धातुः कथं धातुः क्लिन्द इति अस्ति खलु। क्लिन्द ए, किक्लिन्द ए, कुहोश्चुः चिक्लिन्द ए चिक्लिन्दे इति रूपं भवति इति भावः। सम्यक्। ततश्च अन्यानि रूपाणि कथं? तानि एकवारं वदामः। चिक्लिन्दे चिक्लिन्दाते चिक्लिन्दिरे, चिक्लिन्दिषे चिक्लिन्दाथे चिक्लिन्दित्वे, चिक्लिन्दे चिक्लिन्दिवहे चिक्लिन्दिमहे। एवं किल। लुटि क्लिन्दिता क्लिन्दितारो क्लिन्दितारः, क्लिन्दितासे क्लिन्दितासाथे क्लिन्दिताध्वे क्लिन्दिताहे क्लिन्दितास्वहे क्लिन्दितास्महे। लृट् क्लिन्दिष्यते क्लिन्दिष्येते क्लिन्दिष्यन्ते क्लिन्दिष्यसे क्लिन्दिष्येथे क्लिन्दिष्यध्वे क्लिन्दिष्ये क्लिन्दिष्यावहे क्लिन्दिष्यामहे। एवं खलु। लोट् क्लिन्दतां क्लिन्देतां क्लिन्दन्तां क्लिन्दथाः क्लिन्देथां क्लिन्दध्वं। नैव मध्यमपुरुषं पुनः वदामि। क्लिन्दस्व क्लिन्देथां क्लिन्दध्वं क्लिन्दै क्लिन्दावहि क्लिन्दामहि। एवं किल। ततः लङ् अक्लिन्दत अक्लिन्देताम् अक्लिन्दन्त, अक्लिन्दथाः अक्लिन्देथाम् अक्लिन्दध्वम् अक्लिन्दे अक्लिन्देवहि अक्लिन्दावहि अक्लिन्दामहि। सम्यक्। लिङ् क्लिन्देत क्लिन्देयातां क्लिन्देरन् क्लिन्देथाः क्लिन्देयाथां क्लिन्देध्वं क्लिन्देया क्लिन्देवहि क्लिन्देमहि। आशीलिङ्लकारः क्लिन्दिशीष्ट क्लिन्दिशीयास्तां क्लिन्दिशीरन् क्लिन्दिशीष्ठाः क्लिन्दिशीयास्तां क्लिन्दिशीध्वं क्लिन्दिशीध्वं क्लिन्दिशीय क्लिन्दिशीवहि क्लिन्दिशीमहि। सम्यक्। लुङ् अक्लिन्दिष्ट अक्लिन्दिषाताम् अक्लिन्दिषत अक्लिन्दिष्ठाः अक्लिन्दिषाथाम् अक्लिन्दिध्वम् अक्लिन्दिध्वम्। एवं किल। अक्लिन्दिषि अक्लिन्दिष्वहि अक्लिन्दिष्महि। लृङ्लकारे अक्लिन्दिष्यत अक्लिन्दिष्येताम् अक्लिन्दिष्यन्त। क्षन्तव्यः। उत्तमपुरुषे नैव मध्यमपुरुषे अक्लिन्दिष्यथाः अक्लिन्दिष्येथाम् अक्लिन्दिष्यध्वम्। उत्तमपुरुषे अक्लिन्दिष्ये अक्लिन्दिष्यावहि अक्लिन्दिष्यामहि। एवं रीत्या रूपाणि। सम्यक्। अग्रे
व्याख्याता कथयति मुदेति मूले पश्यन्तु मुदहर्षे कथयति हर्षः नाम कः तद् व्याख्याता कथयति हर्षस्तुष्टिः तुष्टिः नाम सन्तोषविशेषः तोषविशेषः तस्मिन् अर्थे मुद् इति धातुः भवति मोदते कथयति व्याख्याता शपि लघुपदगुणः अर्थात् मुद् ता मुद् शप् ता लघुपदगुणः पुगन्तलघुभूतस्य चैतन्येन एवं खलु मोद अ ता मोदत तित आत्मनेपदानान्टेरे मोदते तर्हि रूपाणि वदामः लटि मोदते मोदेते मोदन्ते मोदसे मोदेथे मोदध्वे मोदे मोदावहे मोदामहे अग्रे मुमुद इति व्याख्याता इङ्गितं करोति मूले च लिटः एकं रूपं दत्तं मुमुदे कथयति असंयोगा लिट् कित् इति कित्वान् गुणः एवं किल इतः परतः अपित् लिट् ए अर्थात् तस्थाने आगतः ए लिटः स्थाने तस्थाने ए लिटस्तजयोरेशिरे च तस्य कित्वं वर्तते अतः कित्वं केन असंयोगात् लिट् इत्यनेन कित्वम् अतः पुगन्तलघुपदस्य चैतन्येन प्राप्यमाणः गुणः निषिद्धः अत्र भवति केन इति च इत्यनेन इति भावः सम्यक् अतः मुमुदे कथमन्यानि रूपाणि मुमुदे मुमुदाते मुमुदिरे मुमुदिशे मुमुदाथे मुमुदित्वे मुमुदे मुमुदिवहे मुमुदिमहे एवं खलु तदनन्तरं तत्र लुट्लकारः तत्र मोदिता मोदितारौ मोदितारः मोदितासे मोदिता मोदितासे मोदितासाथे मोदितासे सत्यं तासस्य मोदितासे मोदितासाथे मोदिताद्वे मोदिताहे मोदितास्वहे मोदितास्महे लृट्लकारे मोदिष्यते मोदिष्येते मोदिष्यन्ते मोदिष्यसे मोदिष्येथे मोदिष्यद्वे मोदिष्ये मोदिष्यावहे मोदिष्यामहे एवं किल लोट्लकारे मोदतां मोदेतां मोदन्तां मोदस्व मोदेथां मोदध्वं मोदै मोदावहै मोदामहै लङ्लकारः अमोदत अमोदेताम् अमोदन्त अमोदथाः अमोदेथाम् अमोदध्वम् अमोदे अमोदावहि अमोदामहि एवं किल विधिलिङ्लकारः मोदेत मोदेयातां मोदेरन् मोदेथाः मोदेयाथां मोदेध्वं मोदेया मोदेवहि मोदेमहि आशीर्लिङ्लकारः मोदिशिष्ट मोदिशीयास्तां मोदिशीरन् मोदिशीष्ठाः मोदिशीयास्थां मोदिशीध्वं मोदिशीय मोदिशीवहि मोदिशीमहि लुङ्लकारः अमोदिष्ट अमोदिषाताम् अमोदिषत एवं खलु अमोदिष्ठाः अमोदिषाथाम् अमोदिध्वम् अमोदिषि अमोदिष्वहि अमोदिष्महि एवं किल ततः तत्र लृङ्लकारः अमोदिष्यत अमोदिष्येताम् अमोदिष्यन्तः अमोदिष्यथाः अमोदिष्येथाम् अमोदिष्यध्वम् अमोदिष्ये अमोदिष्यावहि अमोदिष्यामहि इत्येवं रूपाणि तत्र भवन्ति सम्यक् ततः ददेति दददाने इत्यस्ति अग्रे धातुः तत्र ददते इति एकं रूपं मूले प्रदत्तं कथं रूपाणि ददते ददाते ददते ददते ददेते ददन्ते एवं खलु ददसे ददेथे ददध्वे ददे एवं खलु ददे ददावहे ददामहे एवं रीत्या लटिरूपाणि सम्यक् व्याख्याता कथयति न मम इति त्यागः दानम् एवं खलु मम नास्ति इदम् एवं रीत्या त्यागः दानमित्युच्यते कथयति न तु द्रव्यत्यागः द्रव्यस्य त्यागः दानं न भवति
कथयति तथा सति धात्वर्थोपसङ्ग्रहात् अकर्मकत्वापत्तेः धात्वर्थेन उपसङ्ग्रहात् यथा स्पर्ध इत्यादिषु चिन्तितं खलु तद्वत् प्रकृते अपि अस्य धातोः अकर्मकत्वं स्यादिति भावः। सम्यक्। अस्तु। लट् लकारस्य अत्र रूपं सिद्धम् एवं किल। ततः अत्र लिटि कश्चन विशेषः उच्यमानः वर्तते। तदर्थम् अग्रे अत्र सूत्रं पठ्यते। व्याख्याता तत्र इङ्गितं कुर्वन्नस्ति। कथयति न शसदद इत्येवं रीत्या सूत्रं प्रति इङ्गितं कुर्वन्नस्ति। अस्तु, वयं सूत्रं समग्रं पठामः। क्षन्तव्यः न शसददवादिगुणानाम् इत्यस्ति सूत्रं। न इति अव्ययपदं भवति। शसददवादिगुणानाम् इति षष्ठीविभक्तेः बहुवचनान्तं रूपं भवति। कथयति तत्र शसददवादिगुण येषां द्वन्द्वः। नाम शसश्च ददश्च कथं विग्रहः शसश्च ददश्च वादिश्च गुणश्च तत्र येषां द्वन्द्वः नाम इतरेतरयोगद्वन्द्वः भवति। शसददवादिगुणानां तेषां शसददवादिगुणानाम् इति। वादि इत्यस्यापि विग्रहः ज्ञेयः। वकारः आदिः येषां ते वादयः एवं खलु। सः एवं सत्यम्। अथवा वकारः आदिः यस्य सः वादिः यः कोऽपि धातुः भवतु नाम सः। सम्यक्। ततः अग्रे कथयति अवयवषष्ठी नाम एषा अवयवषष्ठी वर्तते। क्व शसददवादिगुणानाम् इति नाम एतेषां तस्य अवयवस्य इति अर्थः लप्स्यते अग्रे। अस्तु। कथयति गुणशब्देन विहितः एव गुणः अत्र गुणशब्देन विवक्षितः। नाम गुण इति शब्दमुच्चार्य यः शब्दः विहितः सः गुणः एव अत्र विवक्षितः। अन्यथा शसिददि ग्रहणवैयर्थ्यात् एवं खलु। नाम गुणशब्देन विहितः यः गुणः सः एव गुणः अत्र विवक्षितः। अन्यथा तद् शसिददि ग्रहणवैयर्थ्यात् यतोहि तत्र शस् अपि च दद् इति धातुद्वये अपि गुणवर्णः एकः अस्ति खलु। कः? षकारोत्तरवर्ती अकारः, दकारोत्तरवर्ती च अकारः। अतः अवयवषष्ठीमाश्रित्य प्रकृते अनयोः अवयवभूतः यः गुणः वर्तते तस्य ग्रहणम् अत्र अवयवभूतः यदि गुणवर्णः वर्तते तर्हि तादृशस्य धातोः ग्रहणं कर्तव्यमिति अर्थः लभ्यते स्म। गुणशब्देन एव शसिददि इत्यनयोः अपि ग्रहणं भवति स्म। तेन शसिददि इत्यनयोः वैयर्थ्यं भवति स्म। अतः ज्ञायते अत्र गुणशब्देन अ ए ओ इत्यादि यः गुणः वर्तते सः न, परन्तु गुण इति शब्दम् उच्चार्य येन सूत्रेण गुणशब्दः विहितः वर्तते तादृशगुणः एव अत्र विवक्ष्यते इति भावः। तस्य च स्पष्टताः प्रयोजनानि च अनुपदमेव अग्रे स्फुटीभविष्यन्ति। सम्यक्। ततश्च नाम गुणविधानेन यत्र अकारः उत्पन्नः भवति तादृशः अकारः गुणशब्देन अत्र विवक्षितः। अस्तु, तदग्रे स्फुटीभविष्यति इत्युक्तमेव। अग्रे गच्छामः। अत एकफलमध्ययनादेशादेर्लिट् इत्यस्मात् अतः इति अनुवर्तते। घ्वसोरेद्धः इत्यतः एत् इति अनुवर्तते। अभ्यासलोपः इति च अनुवर्तते। नाम घ्वसोरेद्धः इत्यस्मात् एत् इत्यपि अभ्यासलोपः इत्यपि अनुवर्तते इति भावः। तदाह शसेरित्यादिनः सूत्रार्थः उच्यते। तत्र सूत्रार्थः द्रष्टव्यः। शसेः ददेः नाम शसधातुः यः अस्ति
ददधातुः च यः अस्ति, यः पठ्यमानः वर्तते, यस्य लट्लकारस्य एव रूपाणि साधितानि एतावता। शसेः ददेः वकारादीनां, वकारादयः नाम वादिः अपि च गुण, वकारादयः सन्ति ये धातवः तेषां, सम्यक् कथयति, गुणशब्देन भावितस्य च यः अकारः तस्य, नाम गुणशब्देन भवति अथवा भाव्यते यः अकारः, क्वचित् केनचन सूत्रेण गुणः भवति इत्युच्यते, गुणत्वेन अकारः लभ्यते, तादृशः च अकारः इति भावः, सम्यक्। तर्हि प्रथमः शसधातुः, द्वितीयः ददधातुः, यः कोऽपि वकारादिः धातुः, अपि च गुणशब्दद्वारा यः अकारः गुणरूपः उत्पन्नः भवति, गुणिति शब्दम् उच्चार्य, सम्यक्, तस्य कथयति एत्वाभ्यासलोपौ न इति। तादृशस्य अकारस्य अथवा तादृश अकारयुक्तस्य एत्वाभ्यासलोपौ न भवतः इति भावः, सम्यक्। तर्हि तत्र व्याख्याता गुणशब्दविषये प्रत्युदाहरणं कथयन् अस्ति। किं कथयति पश्यन्तु। गुणशब्देन इति किं पेचे इति कथयति। अत्र पचेः अकारस्य गुणत्वे अपि, नाम पच धातुः यः अस्ति तत्र डुपचष्पाके इति धातुः भवति खलु, पच् इति अवशिष्यते, तस्य अनुबन्धलोपं विधाय तत्रैव कथयति, नाम तस्य अकारस्य, नाम पकारोत्तरवर्ती यः अकारः वर्तते पच् इति धातुः, तस्य गुणत्वे अपि, नाम सः गुणवर्णः अस्ति, तथापि गुणशब्देन विहितत्वाभावान् नायन्निषेधः, नाम गुणशब्दत्वेन सः गुणवर्णः न विहितः वर्तते, नाम अकारः न विहितः वर्तते, यतोहि सः तु मूलतः एव तत्र वर्तते इति भावः, नाम धातौ मूलतः एव सः वर्तते इति भावः। अतः तत्र एत्वाभ्यासलोपयोः निषेधः न भवति। पच पच ए, पपच ए, एत्वं भवति अभ्यासलोपश्च, पेच ए पेचे इति रूपं सिद्धं भवति पच धातोः आत्मनेपदपक्षे, उभयपदी अयं धातुः भवति। एवं खलु, यतोहि स्वरितेत् अयं धातुः, अतः स्वरितञ्यतः कर्तृविराये क्रियाफले इत्यनेन उभयपदित्वं सिद्ध्यति भवतु नाम। अग्रे उच्यते किमुक्तं, गुणशब्देन विहितत्वाभावान् नायन्निषेधः। अस्तु, अग्रे पृधातोः पपरतुः इति गुणस्योदाहरणम् इति कथयति। नाम गुणस्य उदाहरणमिदम् उच्यमानं वर्तते। पृधातुः अस्ति, पालनादि अर्थेषु प्रायः, तत्र गुणः भवति, केन भवति, प्रायः उदोष्ठ्यपूर्वस्य इत्यनेन, उदादेशः, एवं खलु। नैव, उदादेशस्तु न भवति, पृ इति भवति खलु, सत्यं सत्यं। पृ इत्यवस्थायां तत्र उः स्थाने अण्, एवं खलु। अत्र तत्र जुहोत्यादिषु अग्रे एकं सूत्रं पठिष्यते, ऋच्छ्रुताम्, एवं खलु। तेन सूत्रेण अत्र गुणः उच्यते, एवं किल। यद्यपि तत् सूत्रं जुहोत्यादिषु अग्रे क्वचित् पठिष्यते, तथापि किञ्चित् अत्रत्यस्य दलप्रयोजनस्य अथवा अत्र स्पष्टतायै इदं ऋच्छ्रुताम् इति अस्ति खलु सूत्रं। किमुच्यते, तत्र तौदादिकऋच्छेः ऋधातोः ऋताञ्च गुणः स्यात्, पपरतुः पपरुः इत्यादीनि उदाहरणानि तत्र दीयन्ते, तानि अग्रे साधयिष्यन्ते एव, एवं किल। अतः तत्र ऋच्छ्रुताम् इत्यनेन सूत्रेण पृधातोः अ इति गुणः भवति, स च रपरसन् प्रवर्तते। किं जातं, पर अतुस्, परपर अतुस्, पपर अतुस्, सम्यक्। ऋच्छ्रुताम् इत्यनेन च यः गुणः उच्यते, सः गुणशब्दम् उच्चार्य उच्यते, ताञ्च गुणः स्यात् इत्युच्यते।
तत्र ततः पूर्वं विद्यमानात् सूत्रात् गुणः इत्यस्य अनुवर्तनं भवति। अतः तत्र ऋतश्च संयोगादेर्गुणः इति एकं सूत्रं भवति, तस्मात् गुणः इत्यनुवर्तते। अतः गुणशब्दम् उच्चार्य तत्र तेन गुणः विधीयते। अतः कारणादेव तत्र अयं निषेधः प्रवर्तते। कः? न शसददवादिगुणानाम् इति। अतः तत्र एत्वाभ्यासलोपौ न भवतः, अन्यथा पेचतुः इति रूपं भवति स्म। अतः एत्वाभ्यास क्षन्तव्यः पेरतुः इति किमपि अनिष्टं रूपं भवति स्म। अपेक्षितं तु किं? पपरतुः इति भावः। अतः तदत्र उच्यमानं वर्तते। इदानीं पश्यन्तु, पृधातोः पपरतुः इति तु गुणस्य उदाहरणं। गुणशब्देन विहितः यः अर् तदेव ऋच्छत्रुताम् इत्यनेन विधीयते खलु। तदवयवत्वात् अकारस्य इति बोध्यम् इति। सम्यक्। नाम गुणशब्दः तत्र गुणशब्दम् उच्चार्य विहितः कः? अ इति। अतः तत्र एत्वाभ्यासलोपौ न भवतः इति भावः। सम्यक्। अग्रे कथयति ददद इति, नाम लिट्, नाम तर्हि दद्धातो दद इति धातुविषये अपि तथैव खलु प्रकृते अपि तत्र एत्वाभ्यासलोपौ प्राप्तौ भवतः, परन्तु न शसददवादिगुणानाम् इत्यनेन निषेधः क्रियते इति भावः। अतः मूले तत्र ददते ददाते दददिरे इति रूपत्रयं दत्तमस्ति खलु। तत्र दददे इत्यत्र कथयति व्याख्याता, ददेर्लिटस्तादेशस्य, नाम लिट् आगच्छति तस्य स्थाने ता इति आदेशः भवति। एषि अर्थात् लिटस्तदयोरेषि रेचितनेन एष इति आदेशः द्वित्वे दददद ए अत एकलमध्ये इति प्राप्तौ एत्वाभ्यासलोपौ न भवतः, नाम न शसददवादिगुणानाम् इत्यनेन एत्वाभ्यासलोपयोः निषेधः क्रियते इति भावः। सम्यक्। ततः तदेव प्रथमपुरुषस्य रूपाणि लिटि मूले दत्तानि एव वर्तन्ते। अस्माभिः समग्रः लिट् लकारः एकवारं वक्तव्यः। ददते दददाते दददिरे दददिशे एवं खलु। दददिशे दददाथे दददिध्वे दददे दददिवहे दददिमहे इति लिटि एवं खलु। लुटि क्षन्तव्य इति लिटि रूपाणि साधितानि। लुटि ददिता ददितारौ ददितारः एवं खलु। ददितारौ ददितासे ददितासाथे ददिताध्वे ददिताहे ददितास्वहे ददितास्महे इति इमानि रूपाणि लुटि। सम्यक्। ततः लृट् लकारे ददिश्यते न वा? ददिश्यते ददिश्येते ददिश्यन्ते ददिश्यसे ददिश्येथे ददिश्यध्वे ददिश्ये ददिश्यावहे ददिश्यामहे। सम्यक्। तदनन्तरं तत्र लोट् लकारः ददतां ददतां ददेतां ददन्तां ददस्व ददेथां ददध्वं ददै ददावहै ददामहै इति लोटि। लङ्लकारे अददता अददेताम् अददन्ता अदधाः अददेथाम् अददध्वम् अददे अददावहि अददामहि। लिङ्लकारे ददेत ददेयातां ददेरन् ददेथाः ददेयाथां ददेध्वम् एवं खलु। ददेय ददेवहि ददेमहि। आशीर्लिङ्लकारे अदशि कथं ददिशीष्ट ददिशीयास्तां ददिशीरन् ददिशीष्ठाः ददिशीयास्थां ददिशीध्वं ददिशीय ददिशीवहि ददिशीमहि। लुङ्लकारे अददिष्ट अददिशाताम् अददिशि अददिष्ठाः अददिशाथाम् अददिध्वम् अददिशि अददिष्वहि अददिष्महि। एवं किल। लुङिमय सम्यगेव उक्तानि वा? पुनः वदामि। अददिष्ट अददिशाताम् अददिशत एवं खलु। अददिष्ठाः अददिशाथाम्
अददित्वम् अददिशि अददिष्वहि अददिष्महि सम्यक्। लृङ् लकारे अददिश्यत अददिश्येताम् अददिश्यन्त अददिश्यथाः अददिश्येथाम् अददिश्यध्वम् अददिश्ये अददिश्यावहि अददिश्यामहि इत्येवं रीत्या तत्र लृङि रूपाणि ज्ञेयानि। सम्यक्। ततः तत्र अग्रे अग्रिमधातुः उच्यते। श्वद स्वर्द आस्वादने इति धातुद्वयम् अस्ति। श्वद स्वर्द आस्वादने अग्रे कथयति आस्वादनम् अनुभवः आस्वादनम् अनुभव इत्युच्यते। अग्रे कथयति प्रीतिविषयी भावात्मिका रुचिर्वा इति। प्रीतिविषयी भावात्मिका तादृशी रुचिः अपि तत्र अनुभवः इत्युच्यते अथवा आस्वादनम् इति वा उच्यते। एवं खलु नाम प्रीतिविषयः प्रीतिविषयेण भावापन्ना काचित् रुचिः प्रीतिविषयी भावात्मिका। तर्विषयी इति दीर्घः ईकारः खलु प्रयुक्तः। सः दीर्घः ईकारः स्त्रीलिङ्गमेव प्रयुक्तं स्यात् वा प्रीतिः विषयः यस्याः सा प्रीतिविषयी एवं वा विषयी च एषा भावात्मिका च प्रीतिविषयी भावात्मिका एषा रुचिः इति एवं किमपि विवक्षितं स्यात् इति चिन्तयामि। तत्र कथयति तदाह अयमिति मूले पश्यन्तु अयम् अनुभवे सकर्मकः रुचौ अकर्मकः एवं नाम अनुभवः भिन्नः विषयः रुचिः भिन्नः विषयः एवं खलु। यतोहि आस्वादनं द्विविधं भवति अनुभवात्मकं रुच्यात्मकं च। आस्वादनम् अनुभवः इत्येव उक्तं खलु। आस्वादनम् अनुभवः प्रीतिविषयी भावात्मिका काचित् रुचिः अपि आस्वादनम् इत्युच्यते। अनुभवः अपि आस्वादनम् इत्यस्य पर्यायः शब्दः भवति। तदाह अयमिति इति मूले उक्तं खलु। अयम् अनुभवे सकर्मकः नाम अनुभवात्मकं यदा आस्वादनं वर्तते तस्मिन् अर्थे अयं सकर्मकः अस्ति नाम धातुद्वये यः कोऽपि यतोहि द्वयोः समानः अर्थः खलु उच्यमानः वर्तते। रुचौ अकर्मकः तदेव व्याख्याता कथयन् अस्ति प्रत्येकाभिप्रायम् एकवचनं नाम अयमिति एकवचनं प्रयुक्तं खलु तत् प्रत्येकम् अभिप्रायं प्रकटयति। नाम श्वदिति धातुना सह अपि सम्बन्धः वर्तते अयम् इत्यस्य स्वर्द इति धातुना सह अपि सम्बन्धः वर्तते अयम् इत्यस्य इति भावः। सम्यक्। रुचौ अकर्मकः रुच्यर्थे तु एतद् धातुद्वयम् अकर्मकत्वेन तिष्ठति इति भावः अथवा स्वीक्रियते। एवं खलु। अग्रे कथयति सूत्रमस्ति श्वद इति धातुः अस्ति खलु तत्र षकारस्य सकारादेशः कर्तव्यः अस्ति अतः तदर्थं सूत्रमुच्यते। धात्वादेः सः असकृत् अस्माभिः श्रुतम् इदं सूत्रं वर्तते तत्तत् प्रकरणे पठनं तु अधुना क्रियमाणम् अस्ति। सम्यक्। कथयति ष इति षष्ठ्यन्तम् शः इति षष्ठ्य नाम प्रकृते धात्वादेः आदौ सर्वस्यापि विग्रहं पश्यामः आदौ पदपरिचयं प्राप्नुमः यः अस्माकं क्रमः अस्ति एव। धात्वादेः इति षष्ठ्यन्तं पदं भवति षष्ठीविभक्तेः एकवचनान्तं भवति।
शः इति अपि षष्ठ्यन्तं भवति, तद् व्याख्याता कथयन्नस्ति। शः इति षष्ठ्यन्तं, सः इति तु प्रथमान्तं भवति। सः इत्यत्र अकारः उच्चारणार्थः वर्तते। सम्यक् कथयति, तदाह धातोः आदेः शस्य सः स्यात्, एवं खलु। धातोः आदिः धात्वादिः, एवं षष्ठी तत्पुरुषसमासः तत्र गृह्यते। न तु धातुः आदिः यस्य सः इति बहुव्रीहिस्तु न शङ्कनीयः। धातोः आदिः धात्वादिः, सम्यक् किमुक्तं, धात्वादेः शस्य सः स्यात् इति खलु। धातोः आदौ यदि विद्यमानः कश्चन षकारः, तस्य स्थाने सकारादेशः भवति इति भावः। तदेव कथयन्नस्ति, षकारस्य सः स्यादित्यर्थः। कथयति, धातुग्रहणं किं नाम, धातुग्रहणं सूत्रे कुतः उच्यते? आदेः शः सः इत्येव सूत्रार्थः कुतः न क्रियते इति चेत्, धातुग्रहणं यदि न क्रियेत तर्हि किं स्यात्? कथयति, षट् कथयति, अत्र आदित्वाभावान्न सकारः, धात्वादित्वाभावान्न सकारः इति। नाम षट् इत्यत्र मूलशब्दः शश इति भवति। यदि आदेः शः सः इति उच्येत तर्हि धातुः यः नास्ति तस्यापि आद्यस्य षकारस्य सकारादेशः स्यात्, तर्हि षट् इति रूपं न स्यात्, परन्तु सट् इति स्यात्, तत्तु अनिष्टं भवति। एवं खलु। कथयति, आदिग्रहणं किम्? आदिग्रहणं कुतः क्रियते? धात्वादेः इत्युक्तं, धातोः शः सः इत्येव कुतः न उच्यते? नाम धातोः यः षकारः तस्य सकारः भवति इति चेत् कथयति, लषति, एवं खलु। नाम लषति इत्यत्र धात्वादिः नास्ति खलु, षकारः लषधातुः कश्चन। तर्हि यदि आदिग्रहणं न क्रियेत तर्हि धातोः अन्ते विद्यमानः यः षकारः अथवा मध्ये क्वचित् विद्यमानः षकारः तस्यापि तत्र सकारादेशः स्यात्। लसति इति अनिष्टं रूपं स्यात्, यद्यपि लसति इत्यपि भवति, परन्तु तत्र भिन्नः धातुः, एवं खलु। कथयति, न चैवमपि षकारीयति इत्यादौ सुब्धात्वादेः अपि शस्य सकारः स्यादिति वाच्यम्, एवं खलु। एकः प्रयोगः अस्ति, कथं? षकारम् आत्मनः इच्छति इत्यस्मिन् अर्थे षकारशब्दात् क्यच प्रत्ययः क्यजन्तः षकारीय इति धातुः सिद्धः भवति, तत्र क्यचित् इत्यनेन ईत्वं भवति, तत्सर्वं वयम् अग्रे पठिष्यामः, एवं खलु। अतः तत्र षकारस्य सकारादेशे सति नाम तर्हि नामधातुः सम्पन्नः एषः कः? षकारीय, तस्मात् लटिति पिशपि षकारीयति इति भवति। तर्हि षकारीयति नामधातुः सम्पन्नः, तर्हि अस्य नामधातोः अपि आरम्भे षकारः अस्ति खलु, तस्य स्थाने सकारः भवतु धात्वादेः शः सः इत्यनेन, तर्हि सकारीयति इति रूपं स्यात् इति चेत् तन् अनिष्टं, षकारीयति इत्येव अपेक्षितं। कथयति, आदेचः उपदेशेषति इत्यतः उपदेशे इत्यनुवर्तते। क्व? धात्वादेः शः सः इति सूत्रं प्रति आदेच उपदेशेषति इत्यनेन इत्यस्मात् सूत्रात् उपदेशः इत्यस्य अनुवर्तनं भवति। सम्यक्। कथयति, एवञ्च षडित्यादावपि उपदेशग्रहण अनुवृत्त्यैव व्यावृत्तिसिद्धेर्धातुग्रहणं भाषे प्रत्याख्यातम्। नाम प्रकृते अस्तु, एवञ्च इत्यतः पश्चात् पश्यामः। आदौ उपदेशे इत्यनुवर्तते, अर्थात् किमुच्यते? उपदेशावस्थायां यः धातुः तत्र षकारादिः वर्तते, एवं किल, तस्य धातोः एव सकारः भवति। यस्तु धातुः तावान् उपदेशेन पठितः, यथा षकारीय इति नामधातवः उपदेशेन पठितः, नामधातूनाम् उपदेशः न कृतः वर्तते, यथा भू एध इत्यादीनां कृतः वर्तते, तद्वद् नामधातोः उपदेशः न कृतः वर्तते। सम्यक्। कथयति,
नाम तदेव उपदेशग्रहणसामर्थ्यात्, नाम आदेश उपदेशेषति इत्यस्मात् उपदेशे इति आगतं, तर्हि षकारीय इत्यादयः धातवः ये वर्तन्ते ते तु नामधातवः नोपदिष्टाः वर्तन्ते। अतः तत्र विद्यमानस्य धात्वादेः नाम नामधात्वादेः षकारस्य सत्त्वं न भवति इति बहवः। एवं खलु। अग्रे उच्यते एवञ्च षडित्यादावपि, नाम षट् इत्यादिषु प्रयोगेषु अपि उपदेशग्रहणानुवृत्त्यैव, एवं किल, नाम उपदेशग्रहणस्य अनुवृत्त्या एव व्यावृत्तिसिद्धेर्धातुग्रहणं भाष्ये प्रत्याख्यातं। नाम षट् इत्यस्य उपदेशः न कृतः वर्तते खलु धातुत्वेन, शशधातुः क्वापि उपदिष्टो वा, अतः धातुग्रहणं कर्तव्यमिति नास्ति। एवं खलु। परन्तु षणान्ता षट् इत्यत्र कथं निर्वाह्यं, सोऽपि उपदेशः एव खलु। इत्येतत् तत्र उच्चारणसामर्थ्यात् सत्त्वं न भविष्यति। अतः धातुग्रहणं भाष्ये प्रत्याख्यातं वर्तते। अस्तु, भाष्यस्य सः विषयः भवतु, नाम अग्रे पश्यामः। ननु धातुपाठे स्वद स्वर्द इत्येवं सकारः एव उपदिश्यताम् वा न वा? नाम आदौ तत्र षकारः पठनीयः धातुपाठे, तदनन्तरं तस्य षकारस्य धात्वादेशस्य इत्यनेन सकारः वक्तव्यः। कुतः इदं सर्वं? तदेव अत्र पूर्वपक्षी आक्षिपन् अस्ति। ननु धातुपाठे स्वदस्वर्द इत्येवं सकारः एव उपदिश्यताम्। एवञ्च धात्वादेशः सः इत्यपि मास्तु। भाष्ये तु धातुग्रहणमेव प्रत्याख्यातं, पूर्वपक्षी कथयन् अस्ति धात्वादेशः सः इत्येव मास्तु, व्यर्थं। धातुपाठे एव तत्र षकारस्य सकारत्वेन उपदेशः भवतु इति चेत् मैवम् एतदधिकमेव जातं, चिन्तनमपेक्षितं। तावन्न समग्रं सूत्रम् एवमास्तु इति भवान् कथं वदति? शृणोतु किम्। ण्यन्तार् लुङि आसिष्वद् इत्यत्र नाम स्वदधातोः णिच् प्रत्ययः क्रियते, स्वदीति धातुः सिद्धः भवति। तस्मात् लुङि तत्र, तस्मात् णिचि लुङि च तत्र नाम स्वदि लुङ्, स्वदि तिप्, लुङः तिपादेशः, तस्य त इति आदेशः भवति। चिलि विकरणप्रत्ययः भवति, तस्य स्थाने चङ् इति आगच्छति, चिलेश्चङ्। स्वदि अ ति, ति इत्यस्य इकारस्य लोपः भवति। स्वदि त अडागमः, अस्वदि अस्वद इ अत, सम्यक् इत्यवस्थायाम् अस्वद इ अत इत्यवस्थायां, नाम तदेव चङि इत्यनेन धातोः द्वित्वं, स्वद स्वद इ अत हलादिशेषः, सस्वद इ अत। ततः तत्र सन्यतः इत्यनेन इत्वं भवति, असि स्वद इ अत। णेरणिट् इत्यनेन णेर्लोपः भवति, असि स्वद अत, असि स्वदत् इति आगतं खलु। तर्हि असि स्वदत् इत्यत्र असि इत्यत्र प्रथमसकारानन्तरं यः इकारः वर्तते तम् इणं, तम् इकाररूपम् इणं निमित्तीकृत्य ततः परतः विद्यमानस्य स्वद इत्यस्य सकारस्य षत्वं भवति। केन सूत्रेण? आदेशप्रत्यययोः इत्यनेन सूत्रेण। किं कथयति? प्रत्ययावयवः यः सकारः, आदेशभूतः च यः सकारः, तस्य इणकवर्गाभ्यां परतः विद्यमानस्य षत्वं भवति। एवं खलु उच्यते। प्रकृते यः सकारः वर्तते अधुना, नाम स्वद् इत्यत्र, सः आदेशभूतः यदि न स्यात्, आदेशत्वं कथं सङ्गच्छते? धात्वादेशः सः। यदि धात्वादेशः सः इति
षकारम् आदौ पठित्वा तस्य स्थाने सकारम् इति न कुर्यात् तर्हि आदेशप्रत्यययोः इत्यनेन सूत्रेण प्रकृते विद्यमानस्य सकारस्य इणः परतः विद्यमानस्य द्वितीयसकारस्य षत्वमपि न स्यात्। अतः असीष्वदत् इत्युच्यते। एतादृशानां रूपाणां तत्र रूपेषु षत्वस्य सिद्ध्यर्थं तत्र धात्वादेः शः सः इति एषा व्यवस्था नितान्तमपेक्षिता। किञ्च तत्र यानि रूपाणि तत्र ये धातुपाठः वर्तन्ते तेषां तत्र षकारादित्वेन पाठः अपि उपयुज्यते, नाम युज्यते इति कथयति। असीष्वदत् इत्यत्र षकारश्रवणार्थकत्वात् धातुपाठे सकारस्यैव उपदेशे तु असिष्वदत् इत्यत्र सकारस्य आदेश सकारत्वाभावेन षत्वा सम्भवात् इति। तदेव यदुक्तमेव। यदि अयं सकारादिः एव धातुः पठ्येत तर्हि तस्य स्थाने कश्चन नाम सः आदेशभूतः सकारः न भविष्यति। तस्मात् आदेशप्रत्यययोः इति यत् अपरत्र नियमः कृतः वर्तते अथवा विधिः यः कृतः वर्तते तेन विधिना षत्वन्न स्यात् इति भावः। असिस्वदत् इति अनिष्टं रूपं णिजन्तं स्यात्, अपेक्षितं तु असिष्वदत् इति। सम्यक् इति कश्चन विशेषः अत्र उक्तः। इदानीम् अग्रे पश्यामः किं कथयति। कथयति अग्रे नन्वेवं सति अनुस्वदते इति प्रयोगः वर्तते। अनु उपसर्गपूर्वकत्वात् स्वद इति धातुः, तस्य अनुस्वदते इति कथयति। अनुस्वदते इत्यत्र आदेशसकारत्वात् एवं खलु, नाम मूलावस्थायां तत्र षकारः भवति, तदनन्तरं तस्य स्थाने धात्वादेशस्य इत्यनेन सकारः भवति। कथयति षत्वापत्तिः इत्यतः आह, नाम षत्वं स्यात् खलु वा न वा? केन? आदेशप्रत्यययोः इत्यनेन, एवं खलु। यतोहि अनु इत्यत्र इण वर्तते, तस्मात् परतः सकार स्वदते इत्यस्य सकारः वर्तते, स च आदेशावयवभूतः नैव आदेशभूतः वर्तते इति कृत्वा आदेशप्रत्यययोः इत्यनेन सूत्रेण तत्र षत्वं स्यात्, एवं किल। अतः षत्वापत्तिः स्यात् इत्यतः सात्पदाद्योः इति मूले पश्यन्तु। धात्वादेः शः सः स्यात् इति सूत्रार्थम् उक्त्वा तदनन्तरम् उक्तवान् सात्पदाद्योः इति षत्वनिषेधः इति। एतेन सूत्रेण षत्वस्य निषेधः उच्यते इति, एवं किल। कोऽर्थः सात्पदाद्योः इति चेत् पूर्वं तद्धितेषु इदं सूत्रम् अस्माभिः पठितं खलु। तत्र तद्धितेषु वा अथवा क्वचित् पठितं पूर्वं, तत्र सस्यषत्वं न स्यात्, अर्थात् साति इति प्रत्ययस्य पदादेः च विद्यमानस्य मूर्धन्यादेशः न भवति, षत्वं न भवति इति भावः। दधि सिञ्चति, मधु सिञ्चति इत्यादीनि उदाहरणानि तत्र भवन्ति। प्रकृते अपि पश्यन्तु, अनुस्वदते एवं खलु इत्यत्रापि तदेव अनुपसर्गपूर्वकस्वद इति धातुः भवति, एवं खलु। तर्हि अत्र षत्वं प्राप्तं भवति स्म, परन्तु सात्पदाद्योः इत्यनेन नाम पदस्य आदौ अत्र तत्र विद्यमानः यः सकारः तस्य स्थाने षत्वादेशः न भवति इति भावः। अपि च अनु इति उपसर्गस्य तु अनुप्रयोगः वर्तते। वस्तुतः पदम् अत्र किं वर्तते? स्वदते, तिङन्तं यद् वर्तते। अतः तस्य पदस्य आद्यः यः सकारः तस्य मूर्धन्यादेशः यः प्राप्तः भवति तस्य सात्पदाद्योः इत्यनेन निषेधः उच्यते इति भावः। सम्यक्। ततः तत्र तत्र सस्वदे नाम लीट् तत्र
लटः रूपं न दत्तं खलु। सस्वदे सस्वदे इति लिटः एव रूपं यच्छन्नस्ति। हा हा, लटः रूपम् अनुस्वदते इत्यत्रैव अन्तर्भूतम्। यद्यपि अनूपसर्गः तत्र वर्तते, अनूपसर्गराहित्येनापि स्वदते स्वदेते स्वदन्ते स्वदसे स्वदेथे स्वदध्वे स्वदे स्वदावहे स्वदामहे एवं रीत्या रूपाणि अत्र वक्तव्यानि। लिटि सस्वदे व्याख्याता कथयति लिटि द्वित्वे संयुक्तहल्मध्यस्थत्वाभावात् एत्वाभ्यासलोपो नेति भावः। स्वद स्व स्व अद सकारवकारयोः संयोगः वर्तते, अतः एकहल्मध्यस्थत्वम् अत्र नास्ति अकारस्य इति कृत्वा तत्र अत एकहल्मध्येनादेशादेर्लिटिति न प्रवर्तते इति भावः। अतः सस्वदे सस्वदाते सस्वदिरे सस्वदिषे सस्वदाथे सस्वदिध्वे सस्वदे सस्वदिवहे सस्वदिमहे इति लिट् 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 लिटि। अधुना अग्रे कः लुट् स्वदिता स्वदितारौ स्वदितारः एवं खलु। ततश्च स्वदितासे स्वदितासाथे स्वदिताध्वे स्वदे स्वदिताहे स्वदितास्वहे स्वदितास्महे। लृट् स्वदिष्यते स्वदिष्येते स्वदिष्यन्ते स्वदिष्यसे स्वदिष्येथे स्वदिष्यध्वे स्वदिष्ये स्वदिष्यावहे स्वदिष्यामहे। लोट् स्वदतां स्वदेतां स्वदन्तां स्वदस्व स्वदेतां स्वदध्वं स्वदै स्वदावहै स्वदामहै एवं किल। ततः लङ् अस्वदत अस्वदेताम् अस्वदन्त अस्वदेथाः अस्वदथाः अस्वदेथाम् अस्वदध्वम् एवं खलु। अस्वदे अस्वदावहि अस्वदामहि। विधिलिङ्गलकारः स्वदेत स्वदेयातां स्वदेरन् स्वद इति अस्ति खलु। स्वदेत स्वदेत स्वदेयातां स्वदेरन् स्वदेथाः स्वदेयाथां स्वदेध्वं स्वदे स्वदावहे स्वदावहि स्वदामहि। स्वदे स्वदेय स्वदेवहि स्वदेमहि एवं लिङ् आशीर्लिङ्गे स्वदिशिष्ट स्वदिशीयास्तां स्वदिशीरन् एवं खलु। स्वदिशीष्ठाः स्वदिशीयास्थां स्वदिशीध्वं स्वदिशीय स्वदिशीवहि स्वदिशीमहि। लुङ् अस्वदिष्ट अस्वदिशाताम् अस्वदिशत अस्वदिष्ठाः अस्वदिशाथाम् अस्वदिध्वम् अस्वदिशि अस्वदिष्वहि अस्वदिष्महि। अस्वदिश लृङ् लृङ् लकारे अस्वदिष्यत अस्वदिष्येताम् अस्वदिष्यन्त अस्वदिष्यथाः अस्वदिष्येथाम् अस्वदिष्यध्वम् अस्वदिष्ये अस्वदिष्यावहि अस्वदिष्यामहि एवं रीत्या स्वदधातोः रूपाणि इमानि भवन्ति। सम्यक्। ततः स्वर्धते इत्यपि अस्ति। स्वर्धधातुः अपि आस्वादनार्थपरकः पठितः खलु, अतः तस्य रूपाणि कथम् इति चेत् स्वर्धते स्वर्धेते स्वर्धन्ते स्वर्धसे स्वर्धेथे स्वर्धत्वे स्वर्धे स्वर्धावहे स्वर्धामहे। लिटि एकं क्रियापदं दत्तमस्ति मौले सस्वर्धे सस्वर्धे सस्वर्धिरे सस्वर्दिषे सस्वर्धे स्वर्धाते सस्वर्धि पुनः वदामि क्षन्तव्य सस्वर्धे सस्वर्धाते सस्वर्धिरे एवं खलु। सस्वर्दिषे सस्वर्धाथे सस्वर्दिध्वे सस्वर्दिषे सस्वर्धाथे सस्वर्दिवहे सस्वर्दिमहे एवं खलु। तदनन्तरं लुट् स्वर्धिता स्वर्धितारो स्वर्धितारः स्वर्धितासे स्वर्धितासाथे स्वर्धिताध्वे स्वर्धिताहे स्वर्धितास्वहे स्वर्धितास्महे। लृट् स्वर्धिष्यते स्वर्धिष्येते स्वर्धिष्यन्ते स्वर्धिष्यसे स्वर्धिष्येथे स्वर्धिष्यध्वे स्वर्धिष्ये स्वर्धिष्यावहे स्वर्धिष्यामहे। लोट् स्वर्धतां स्वर्धेतां स्वर्धन्तां स्वर्धस्व स्वर्धेतां स्वर्धध्वं स्वर्धै स्वर्धावहै स्वर्धामहै। लङ् अस्वर्धत अस्वर्धेताम् अस्वर्धन्त अस्वर्धध्वम्
तथाह अस्वर्देथाम् अस्वर्दध्वम् अस्वर्दे अस्वर्दावहि अस्वर्दामहि। विधिलिंग स्वर्देत स्वर्देयातां स्वर्देरन् स्वर्देथाः स्वर्देयाथां स्वर्देध्वं स्वर्देया स्वर्देवहि स्वर्देमहि। आशीर्लिंग स्वर्दिशीष्ट स्वर्दिशीयास्तां स्वर्दिशीध्वं स्वर्दिशीरन् मध्यमपुरुषे स्वर्दिशीष्ठाः स्वर्दिशीयास्थां स्वर्दिशीध्वं स्वर्दिशीय स्वर्दिशीवहि स्वर्दिशीमहि। लुङ् अस्वर्दिष्ट अस्वर्दिशाताम् अस्वर्दिशत अस्वर्दिष्ठाः अस्वर्दिशाताम् अस्वर्दिध्वम् अस्वर्दिशि अस्वर्दिष्वहि अस्वर्दिष्महि। लृङ् अस्वर्दिष्यत अस्वर्दिष्येताम् अस्वर्दिष्यन्त अस्वर्दिष्यथाः अस्वर्दिष्येथाम् अस्वर्दिष्यध्वम् अस्वर्दिष्ये अस्वर्दिष्यावहि अस्वर्दिष्यामहि। एवं रीत्या स्वर्धधातोः अपि रूपाणि एवं तत्र ज्ञेयानि। अग्रे कथयति ऊर्देति। मूले ऊर्दमाने क्रीडायां च इत्येवं धातुः उक्तः खलु। अतः तत्र कथयति चकारात् आस्वादनेऽपि इति केचित्। नाम तत्र धातुपाठे ऊर्दमाने क्रीडायां च नाम अत्र चकारग्रहणसामर्थ्यात् तत्र आस्वादनार्थे अपि अयं धातुः भवति इति केचन कथयन्ति। सम्यक्। तत्र निष्पन्ने क्रियापदे दीर्घः ऊकारः अपेक्षितः। ऊर्दते ऊर्देते ऊर्दन्ते इत्येवं रीत्या रूपाणि अपेक्षितानि। परन्तु सः दीर्घः ऊकारः कथं वा लब्धः भवेत् तदर्थम् अत्र अग्रे सूत्रम् आरभ्यते। तच्च सूत्रं भवति एवं कथम् उपधायां च इत्यस्ति। सम्यक्। सूत्रे द्वे पदे भवतः उपधायाम् इति एकं पदं सप्तमी विभक्तेः एकवचनान्तं भवति। च इति तु अव्ययपदं भवति। सम्यक्। ततश्च तत्र नाम किं किम् अत्र अनुवर्तते तत् कथयति व्याख्याता। सिबिधातोरुर्वा इत्यतः धातोः इत्यनुवर्तते। र्वोर्वधाया दीर्घ इकः इत्यतः र्वोरिकः इति नाम र्वोः इति पदम् इकः इति च पदम् अनुवर्तते। हलि च इत्यतः हलि इति च अनुवर्तते। सम्यक्। उपधयोः इत्यर्थे उपधायाम् इति आर्षं नाम उपधयोः इत्यस्मिन् अर्थे नाम उपधयोः इति द्विवचनमस्ति। उपधायाम् इति तु एकवचनमस्ति। अतः उपधयोः इत्यस्मिन् अर्थे उपधायाम् इति एकवचनं यत् प्रयुक्तं तत्तु आर्षत्वात् साधुः इति मन्तव्यम्। सम्यक्। तदार्षं तदाह धातोरित्यादि नाम सूत्रार्थः द्रष्टव्यः। किमुक्तं धातोः उपधाभूतयोः रेफवकारयोः नाम उपधाभूतः यः रेफः उपधाभूतश्च यः वकारः तस्य हल्परयोः नाम अस्मात् परतः हल् अपेक्षितः एवं खलु। हल्परयोः परतः इकः दीर्घः स्यात् नाम इकः दीर्घो भवति इति भावः। नाम उपधाभूतः रेफः अपेक्षितः अथवा वकारः अपेक्षितः आभ्यां परतः हल् वर्णः अपेक्षितः। सम्यक्। तदा इकः दीर्घः भवति। एतत् सर्वम् उर्द् इत्यत्र वर्तते। पश्यन्तु एवं खलु। सूत्रस्य समन्वयनं कृत्वा पश्यन्तु। धातुभूत उपधयोः रेफवकारयोः अत्र उर्द् इत्यत्र उपधाभूतः रेफः अथवा वकारः अस्ति वा इत्येतत् अस्ति। कः अस्ति? रेफः अस्ति। हल् परयोः तस्मात् रेफात् परतः हल् अस्ति वा इत्येतत् अस्ति। कः अस्ति? दकारः अस्ति। उर्द् इत्यत्र दकारः। सम्यक्। परतः इकः दीर्घः स्यात् नाम इक् कः अस्ति? उकारः अस्ति तस्य दीर्घो भवति इत्युच्यते। सम्यक्।
अत्र विद्यमानानि यानि रूपाणि सन्ति तेषां वयं सिद्धिम् अग्रिमे पाठे करिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। अत्रैव मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतराम्। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च अस्माकं क्रमे भुवादिप्रकरणस्यास्य अयं 53तमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।